श्रीमद्भगवद्गीतै अद अष्टमोऽध्यायः 14வது श्लोकम् अनन्यचेता सततं यो मां स्मरति नित्यचक तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयव शाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्म भुवनाल्लोकाः पुनरावर्तिनो अर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते शकस्त्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां देहोराद्रवितो जनाः अव्यक्ताद्व्यक्तयः सर्वा प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैव व्यक्तसंज्ञके भूतग्रामस एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वच पार्थ प्रभवत्यहरागमे परतस्मात् भावोऽन्यो अव्यक्तो व्यक्तदात् सनातनः यस्य सर्वेषु भूतेषु नत्यस्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तस्तमाहु परमां गतिं यं प्राप्य न निवर्धन्ते तत्ताम परमं मम पुरुषः स परपार्थ भक्त्या लभ्यस्त्वनन्यया अशान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृतं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्ल षण्मासा उदरायणं तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः धूमो रात्रिस्तदा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमशं ज्योतिः योगे प्राप्य निवर्तते शुक्लकृष्णे गतिखेते जगतः शाश्वते मते एकया यात्यनावृद्धि मन्यया वर्धते पुनः नैते श्रुतिपार्थ जानन् योगी मुख्यति कच्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यबलं प्रतिष्ठम् अद्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चात्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द सद्गुरुनाथ महाराज की जय।